हरे कृष्ण राधे राधे। श्रीमद्भगवद्गीता पंचदश अध्याय पुरुषोत्तम योग। श्री भगवानुवाच ऊर्ध्वमूलमदेश्वाखम् अश्वत्थं प्राहुरव्ययं छन्द्यासि यस्य पर्णानि यस्तं वेद स वेदवित्। अधश्च ध्रुवं प्रसितास्य शाखा गुणप्रविदः विषया प्रवालः अधश्च मूलाननुसन्तानि कर्मानुबन्धि मनुष्यलोके। न रूपमस्य तथोपलभते नास्तो नो चादिन च संप्रतिष्ठम्। अश्वत्थमेनं सुवीरुमूलम् असङ्गशस्तेन धीरेण चित्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूय तमेव चार्यं पुरुषं प्रपद्ये यतः प्रविद्ये प्रसिता पुराणे। निर्माणमोहाजितसङ्गदोषा आध्यात्मनित्या विनिवेतकामा द्वन्द्वे विमुक्ता सुखदुःखसङ्गे गच्छन्ते मुरा पदमभयं तत् न तद्वासयति सूर्यो न शशाङ्को न पावक यद्गता न निर्वन्ति तद्ध्याधं परमं मम। ममेवांश जीवलोके जीवभूत सनातन मनःषष्ठानीन्द्रियाणि प्रकृतिस्थानि कर्षति। शरीरं यद्वाप्नोति यच्चापुत्रमतीश्वर गृहीते तानि संयाति वायुगन्धानि वाशयत्। श्रोत्रं चक्षुस्पर्शनं च रसनं ज्ञानमेव च अधिष्ठाय मनश्चायं विषयानुपसेवते। उत्क्रामन्तं स्थितं वापि भुञ्जानं वा गुणावृतं विमूढानानुपश्यन्ति पश्यन्ति ज्ञानचक्षुषं। यतन्तो योगिनश्चैनं पश्यतात्मनवस्थितं यतन्नोपकृतात्मानो नैनं पश्यन्त चेतसः। यदादितो गतं तेजो जगद्भासयतेऽखिलं यच्छन्दमसि यच्छाग्नो तत्त्वेजो विधिमामकम्। गामाविश्य च भूतानि धारयामोऽहमोजसा पुष्पामि चौषधी सर्वा सोमभुक्ता रसात्मक। अहं वैश्वानरो भोक्ता प्राणिनां देहमाश्रिता प्राणाप्राणसमायुक्ता पचाम्यन्नं चतुर्विधं। सर्वस्य चाहं हृदि सन्निविष्टो मत्तस्मृतिर्ज्ञानमुपयनं च वेदैश्च सर्वैरहमेव वेदो वेदान्तकृद्वेदिदेव चाहं। दाविमो पुरुषो लोके षडक्षराक्षरैव च षडक्ष सर्वाणि भूतानि कूटस्थोऽक्षर उच्यते। उत्तमो पुरुषोऽस्मत् परमावेदाहितः त्रैलोक्यत्रयमाविश्य विवर्तवे ईश्वर। तस्मात् शरणमतीतोऽहम् अक्षरादपि चोत्तमम् अतोऽस्मिन् लोके वेदैश्च पठितः पुरुषोत्तमम्। यो मामेव स संमूढा जानाति पुरुषोत्तमं स सर्वविद भजति मां सर्वे भावेन भारत। इति गुह्यतं शास्त्रमिदमुक्तं मया नघ एतद्बुद्ध्वा बुद्धिमान् स्यात् कृतकृतश्च भारत।